मन्त्रः तृतीयः प्रमुख महाराजस्य क्षमायाचना मन्त्रः। आदेशः हरिः ओम्। ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे। ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलंकिने नारायणाय तदाशिषा। हे स्वामिन् क्षमा सहस्रवारं सेवकोऽयमपराधी कृतानन्ताः क्षतयः आद्यन्तः स्वामिन् श्रीनिष्कलङ्किन् नारायण भवान् जम्बुद्वीपाधिपतिः विष्णु नारायण विश्वाधार सृष्टिसर्जनहार जम्बुद्वीपे धृतोऽवतारः निशीतु कुरु चिन्तां दिवा कुरु कृपां स्नेहदृष्टिं विधेहि सेवकानां दुःखदरिद्रता निवारणं विधेहि। युगगुरुः महाराजः। ॐ श्रीनिष्कलङ्किने नारायणाय नमो नमः। मन्त्रः चतुर्थः प्रमुखेन विष्ठर पुरस्तात् स्तुतिगेयः मन्त्रः। आदेशः हरिः ओम्। ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे। ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलंकिने नारायणाय भवदाशिषा। प्रथम शब्दस्तु ओंकारः। ओंकारात् कंपन शब्दाभासः। निरंजनः निराकारः। भवान् सृष्टि सृजनहारः स्वामिन् स्वामिन् त्वया धृतो अवतारः। धर्मेऽपि भवान् नेपथ्य रूपः स्वामिन् सृष्ट्वापि तथैव प्रकटो भवान् भवानेव प्रत्यक्षः। भवान् निरन्तरः नित्यः आद्यः अनन्तोऽपि भवान्। कला भवताम् अस्तित्वमपि भवताम् भावो भक्तिः श्रद्धा च अस्माकं वयं सेवका अपराधिनः स्वामिन् भवान् क्षमादाता सेवकेभ्यः दर्शनानि देहि अन्तिमकाले तु उद्धारः कर्तव्यः सिंहासनमागत्य उपविशन्तु कृतापराधान् क्षमध्वम् अन्यापराधान् कारयन्तु 5 9 7 12 13 कोटिवारं मेलनं कारयन्तु चतुरक्षितिलक्ष प्रदक्षिणाम् अवरन्धन्तु गंगादर्शनं कारयन्तु स्वामिन् ऐक्यं कुर्वन्तु द्वैतं दूर्वीकुर्वन्तु धर्मं स्थापयन्तु पापं छिन्दन्तु सत्संगतावेव स्थापयन्तु व्यसन साहाय्यं कुर्वन्तु याचक साहाय्यं कुर्वन्तु आवागमनम् अपसारयन्तु। युगगुरुः महाराजः। ॐ श्रीनिष्कलंकिने नारायणाय नमो नमः। मन्त्रः पञ्चमः प्रमुख महाराजस्य स्वदक्षिणपादं विष्ठराधारीकरणेन प्रार्थना मन्त्रः। आदेशः हरिः ओम्। ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे। ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलंकिने नारायणाय तदाशिषा। हे आत्मन् सदैव अखण्डो विनाशि प्राप्तः स्वामी प्राप्तः स्वामी दर्शनम् अवाप्तम् ऋषिवराणाम् आधिपत्यम् अवाप्तम् स्वर्गम् अवाप्तः स अवाप्तः अनन्तकोटि सत्संगः अवाप्तः। युगगुरुः महाराजः। ॐ श्रीनिष्कलंकिने नारायणाय नमो नमः।
मन्त्रः षष्ठः घटासनाय पट्टस्थापन मन्त्रः आदेशः हरिः ओम् ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय तदाशिषा। स्वामिन् भवान् हि स्वयं ओंकारे शक्ति रूप जपांसि कृतानि शक्ति रूप विरचितो यं संसारः शक्तिरेव उत्तमाचारः अधः शक्तिः उपरि च कलाः पंचदेवाः सर्वत्र व्याप्ताः आसन शक्तिः सत्वगुणी तेजः सत्वगुणः निरञ्जनं सृष्टवान् श्रेष्ठा शक्तिरेव मृत् ऋते मृत् न कोऽप्यपायत मृदेव घटः मृदेव पटः मृदेव मोक्षस्य निर्वाणपन्थाः। युगगुरुः महाराजः ॐ श्री निष्कलङ्किने नारायणाय नमो नमः। मन्त्रः सप्तमः पट्टस्थापने नमस्कार मन्त्रः आदेशः हरिः ओम् ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय तदाशिषा। स्वामिन् भवद्दशावतारान् प्रणमामि पृथिवीं प्रणमामि मातरं वसुन्धरां प्रणमामि स्वामिन् अगम्योऽसि अमृतोऽसि नित्योऽसि कर्तासि दर्शनं देहि मातः वसुन्धरे भवतीं प्रणमामि। युगगुरुः महाराजः ॐ श्री निष्कलङ्किने नारायणाय नमो नमः। मन्त्रः अष्टमः पट्टे अक्षतस्थापन मन्त्रः आदेशः हरिः ओम् ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय तदाशिषा। प्रथमः आद्यः निरञ्जनः धुन्धुकारः सृष्टिविस्ताराय ब्रह्म विष्णुदैवतैः धृतावताराः धुन्धुकारे ध्यानं कृत्वा 36 युगाः 84 प्रदक्षिणाश्च ऐदं प्राथम्येन कृताः। प्रथमं निर्मितं ब्रह्म शरीरं ततः आत्मरत्नं ततः प्रकटितः सत्वगुणः ततः सर्जितौ सूर्याचन्द्रमसौ नारायणः मूर्ति चतुष्टयं ससर्ज चतुरो वेदाः ओंकारश्च तेन सर्जितः सत्पन्थाः अवतारं धृत्वा बद्धो बन्धः। हे स्वामिन् अथर्ववेद रूप सिंहासनम् आगच्छन्तु घटमागत्य वसतु पट्टस्य पूजायां तिष्ठन्तु कलशे कलां धारयन्तु घटस्वरूपिणी आगत्य विश्रमन्ताम्। आद्य ब्रह्मणा घटपट्टः स्थापितः चतुर्षु दिक्षु रक्षाबद्धा अनन्त चरित्रगानं कृतं सैव कर्ता अस्य मर्त्यलोकस्य देवलोकस्य परलोकस्य च गद्गङ्गायाः आज्ञापराणां सेवकानाम् आमन्त्रणं स्वीकुर्वन्तु कलशे भवत्कलां धारयन्तु। निरञ्जन निष्कलङ्किन् नारायण युगगुरुणा आद्य ब्रह्मणा दर्शनानि प्रदत्तानि युगगुरोः तपसः आशिषा 12 कोटि जीवोद्धारः सञ्जातः। युगगुरुणा निर्दिष्टः धर्मः जप्तानि जपांसि तेन धाम पावनीकृतं ब्रह्मणा विष्णुना साक्षित्वं प्रदर्शितं प्रमुख महाराजाः सपादलक्ष्यं स्थापिताः। युगगुरुः महाराजः ॐ श्री निष्कलङ्किने नारायणाय नमो नमः। मन्त्रः नवमः पट्टे चतस्रुषु दिक्षु वेदस्य प्रतीकानां स्थापन मन्त्रः आदेशः हरिः ओम् ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय तदाशिषा। स्वामिन् अद्य कलियुगो वर्तमानः
पश्याद्य नारायणस्य स्थानं घटे ब्रह्मा घटे विष्णुः घटे देवो महेश्वरः घटे चतुर्दशानां लोकानां वासः 33 कोटि देवतानां वासः घटमध्ये ब्रह्म विष्णु परिवारः यदि अद्य कलियुगे स्यात् तत् वासः पात्र निष्कलङ्किन् नारायण इदं सिंहासनं भवतां भवान् तिष्ठतु भवान् उपविशतु भवतां धर्मः भवतां कर्म भावो भक्तिः श्रद्धा च अस्माकं वयं सेवकाः अपराधिनः अस्मान् स्वचरणयोः स्थापयतु सद्भवतां दत्तं भवतां विपदि साहाय्यं करोतु याचकेभ्यः साहाय्यं ददातु आवागमनं दूरीकरोतु युगगुरुः महाराजः ॐ श्री निष्कलङ्किने नारायणाय नमो नमः। मन्त्रः दशमः पट्टे वेद प्रतीकानां स्थापनानन्तरं प्रणाम मन्त्रः आदेशः हरिः ओम् ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय तदाशिषा प्रथम आद्यो नारायणस्तेने तादिशो निर्दिष्टाः चतस्रः चतुःषु दिक्षु स्थापितानि चत्वारि स्थानानि तत्र युगगुरुणा दर्शितानि हरिधामानि प्रथम द्वितीय तृतीय चतुर्थ कल्पानां शाखाः कृताः युगगुरुणा हरिनाम पठितं शङ्खाः मेघाः किन्नराः अनन्ताः येन च युगगुरुः ब्रह्मांशुः निश्चलितः कृतः युगगुरुः महाराजः ॐ श्री निष्कलङ्किने नारायणाय नमो नमः। मन्त्रः एकादशः कलशं धूपेन धूपयित्वा कलशकर्त्रे आवाहन मन्त्रः आदेशः हरिः ओम् ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय तदाशिषा धूपोज्ज्वलति अगरुः ज्वलति भवपीडा परिभवति देवो जागर्ति तत्र दैत्याः धावन्ति तत्र धूपं तत्र देवः तत्र पूजा अगम्य निरञ्जन निराकार अन्यो न द्वितीयः युगगुरुः महाराजः ॐ श्री निष्कलङ्किने नारायणाय नमो नमः। मन्त्रद्वादशः कलशे दिव्यज्योतितः दिव्यता प्राप्ति मन्त्रः आदेशः हरिः ओम् ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय तदाशिषा गुरुर्दीपः गुरुर्देवता ऋते गुरोः गूढतमः ऋते गुरोः युक्तिः ऋते गुरोः मुक्तिर्न मनः कीलकम् गुरुमन्त्रः कुञ्जिका उद्घाटयतु धर्मस्य द्वारम् पश्यतु नारायणस्य कार्पण्यम् तरन्तु भवसागरपारम् जागृयात् ज्योतिः पालयेत् तत्र अपवित्रता युगगुरुः महाराजः ॐ श्री निष्कलङ्किने नारायणाय नमो नमः। मन्त्रः त्रयोदशः कलशे जलस्वरूपेण श्री विष्णु भगवतः आवाहन मन्त्रः आदेशः
हरिः ओम्। ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे। ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय तदाशिषा। ॐ उनादः सादः शब्दः सत्त्वं तेजः बिम्बः स्वत एव आगतो अण्डः हिरण्यगर्भः गर्भोत्सृष्टं पिण्डं पिण्डे इच्छा इष्टा अनन्ता लीला मृष्टा गर्भं छित्त्वा आगतः चतुर्मूर्तिं स्थापितवान् आदेशमुक्त्वा ओङ्कारः मूर्तिचतुष्टयं प्रकटितवान् निर्गालिता वाणी निर्मिताश्च वेदाः मृगतृष्णिकावत् पृथग् वेदाः हरिः अंशे अस्ति बहु स्थलं कृत्वा सत्त्वगुणः सृष्टः सत्त्वगुणमन्त्रस्तु अजपा जपः चतुर्मूर्तिस्त्वं निरञ्जनः अनन्तत्वात् एव उपन्यस्तं ब्रह्म आद्य ब्रह्मणा स्थापितो धर्मः स्वामी पुरुषस्तु शक्तिसारः विष्णुस्तु जलं कलशस्तु कर्ता आशापूर्णा वासं कुरु सत्त्वगुणं प्रकाशय कलशे कलां कुरु ऋषिवर जीवान् पावनान् कुरु युगगुरुः महाराजस्तु प्रस्तुयात् जम्बुद्वीपे कुमारिका क्षेत्रे श्रीनिष्कलङ्की नारायण रूपेण कलशे कलां कुरु घटे वासः पूर्णः अस्ति युगगुरुः महाराजः। ॐ श्रीनिष्कलङ्किने नारायणाय नमो नमः। मन्त्रः चतुर्दशः। कलशस्थापनं विधाय नमस्कार मन्त्रः। आदेशः हरिः ओम्। ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे। ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय तदाशिषा। विष्णु प्रकटिते महानानन्दो शक्ति प्रकटिते अनंत तत्त्वं हे स्वामिन् तव सिंहासनं स्थापयतु त्वं सत्त्वगुणात् परं याहि घटे वासं कुरु अनन्तवारं स्थापय अनन्तवारं वद अथर्ववेदवचनात् फलदायी भव त्वया आद्येन नारायणेन स्वकलां प्रकाश्य त्रिदेवोत्पत्तिः कृता स देवः युगे युगे आगत्य अवतरितः घटे ब्रह्मा घटे विष्णुः घटे देवो महेश्वरः अथर्ववेदस्य कलां विदेहि घटे ईश्वरः त्वमेव कर्ता त्वमेव हर्ता आद्य ब्रह्मणा घटे पट्टे स्थापिते चतुर्दिक्षु दिग्रक्षणं विहितम् अनन्तरूपेण चरित्राणि विहितानि कर्तुर्मूर्तिः शोभना युगगुरुः महाराजः। ॐ श्रीनिष्कलङ्किने नारायणाय नमो नमः। मन्त्रः पञ्चदशः। कलशे अक्षत ब्रह्मस्थापन मन्त्रः। आदेशः हरिः ओम्। ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे। ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय तदाशिषा। प्रथम आद्यो निरञ्जन ओङ्कार ओङ्कारात् धुन्धुकारः सृष्टे विस्तरो विहितः स्वामिन् त्वयावतरिता अवताराः मनसि स्नेहोद्धृतो हरिणा तदानीं सृष्टमेकं ब्रह्मक्षेत्रं ब्रह्मतनोः सञ्जातः सत्त्वगुणः तेन जातम् आत्मानं रत्नं पुष्कलम् हरिणा दृष्ट्या कार्याणि कृतानि सृष्टः पिण्डः प्राणश्च पिण्डे स्थापिता माया अनन्तस्वरूपी देहो निर्मितः जलाक्षते वासं कुरु आद्य निरञ्जने प्रकाशः कलशे चतुर्मूर्तिर्मिलित्वा योजयतु युक्तिम् ऋषिवर जीवेभ्यो मुक्तिं यच्छ जम्बुद्वीपे भरतखण्डे कुमारिका क्षेत्रे स्थिरो भव त्वं निरञ्जनः निष्कलङ्की नारायणः युगगुरो आद्य ब्रह्मन् त्वं कलशे कलां धारय घटे वासं विधेहि युगगुरुः महाराजः। ॐ श्रीनिष्कलङ्किने नारायणाय नमो नमः।
मन्त्रः षोडशः कलशे अक्षत ब्रह्म स्थापनानन्तरं नमस्कार मन्त्रः आदेशः हरिः ओम् ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलंकिने नारायणाय तदाशिषा। हे स्वामिन् अक्षत ब्रह्म स्वरूपेण त्वमसि घटपट्ट स्वामी त्वमसि घटे पदवासः स्वामिन् दाता भोक्ता च त्वं ब्रह्म विष्णु महेश आद्य नारायण आद्य शक्ति स्वरूपेण त्वमेव आद्यानन्त स्वामी त्वम् अथर्ववेद कलां विदेहि त्वं प्रकट रूपं धर हे जम्बुद्वीपाधिपते युग गुरुः महाराजः। ओम श्री निष्कलंकिने नारायणाय नमो नमः। मंत्रः सप्तदशः घटे पुष्पस्वरूपेण महेश्वरस्य आवाहनं कृत्वा पूजन अर्चन मंत्रः आदेशः हरिः ओम् ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलंकिने नारायणाय तदाशिषा। हे स्वामिन् पत्र पुष्प भोक्ता त्वमेव स्वामिन् पत्र पुष्प स्वीकारं कुरु स्वामिन् पत्र पुष्प मध्ये वासं कुरु स्वामिन् त्वन्नाम्नि समर्पितो भवेयम् स्वामिन् त्वं परम पवित्रः स्वामिन् त्वं भाग्यविधातः स्वामिन् त्वमिष्टः स्वामिन् त्वं रक्षकः स्वामिन् त्वं जगत्स्रष्टा स्वामिन् त्वम् आद्य स्वामिन् त्वम् अन्तः स्वामिन् त्वम् अवतारः स्वामिन् त्वं पात्रः स्वामिन् त्वं श्रीमत्स्यः श्रीकूर्मः श्रीवराहः श्रीनृसिंहः श्रीवामनः श्रीपरशुरामः श्रीरामः श्रीकृष्णः श्रीबुद्धः। हे स्वामिन् त्वं श्रीनिष्कलंकी नारायणः सर्वेभ्यो दर्शनं देहि। हे स्वामिन् त्वयि समर्पितः अनन्ताः अवगुणा अस्माकं वयं सेवका अपराधिनः त्वं स्वामी क्षमादाता जम्बुद्वीपे कुमारिका क्षेत्रे ऋषिवर जीवेभ्यो दर्शनं देहि स्वामिन् कृपा कुरु स्वामिन् कलशे कलां विधेहि। हे महेश्वर स्वामिन् सत्वगुण रूपेण पुष्पवास मध्ये सुखमायाहि पुष्प रूपेण कलश मध्ये कलां धरोतु स्वामिन् युग गुरुः महाराजः। ओम श्री निष्कलंकिने नारायणाय नमो नमः। मंत्रः अष्टादशः घटपट्टयोः अबीर गुलाल चूवा चंदनादिभिः पूजन मंत्रः आदेशः हरिः ओम् ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलंकिने नारायणाय तदाशिषा। हे स्वामिन् केसर कस्तूरी भोक्ता त्वमेव हे स्वामिन् अगरु चंदन भोक्ता त्वमेव हे स्वामिन् सुगंधि तैलस्य अबीर गुलालयोः च भोक्ता त्वमेव हे स्वामिन् सकल परिबल वासना भोक्ता त्वमेव हे स्वामिन् दाता भोक्ता च त्वमेव हे स्वामिन् चूवा चंदन केसर कस्तूरीं सुगंधि तैलं गुलालम् अबीरं तथा एतेषां वासनायाः स्वीकारं विधेहि युग गुरुः महाराजः। ओम श्री निष्कलंकिने नारायणाय नमो नमः।
मन्त्रः एकोनविंशः हर्यञ्च गायत्री मन्त्रः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् आदेशः हरिः ओम् ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलंकिने नारायणाय तदाशिषा। हे स्वामिन् त्वं प्रथम परमेश्वरः आदिकाले सर्वत्र जलमेव आसीत् भवत्प्रीत्या पृथिवी तु अंगाररहिता सर्वमपि प्रलयकाले गतमासीत् प्रथमः वर्णः कंपनयुक्तः धुन्धुकारः समुत्पन्नः तदा तु अद्यः निरञ्जनः निराकारः स येन के चिह्नानि प्रवर्तन्ते दिव्यत्वं देहि नारायण भवतः ध्यानमेव स्यात् तदा भवतु हस्ताभ्यामेव सत्त्वस्योद्भूतिः तदा निरञ्जनः स निराकारः तदा स नीलवर्णो धुन्धुकारः तदा न रवः न शब्दः न तु गेयः न तु ओङ्कारः नोत्पत्तिः न रैवतः न रचना न पवनः न आपः न वाजः न वाणी न वेदः न भेदः न जलं न वा पद्मं न सम्पत्तिः नापत्तिः न पर्वतः न पाषाणः न आद्यः न नावः न समुद्राः न सागराः न शिखरं न वा कैलासो न मेरुः न मेखला न स्वर्लोकः न नरकः न मृत्युः न पातालः न पृथिवी न नभः न चन्द्रः न सूर्यः न तारकाः न ध्रुवः न मेघः न मण्डलं वा न रेणुका न अहः न वा निशा न हुङ्कारः न जननं न मरणं न च सृष्टिः न संयोगः न भावः न भयः न रूपं न रेखा न रागः न भाषा न दमः न पादः न रीतिः न कृतिः न योगो न युक्तिः न च शक्तिः न हि भक्तिः न मोहः न माया न कामः न काया न च कोऽपि भेदभावः तदानीमासीत्। हे स्वामिन् तदानीमाद्य निरञ्जनेन सर्जिता सृष्टिः प्रथमो नीलवर्णो धुन्धुकारः मध्ये पूतः ओङ्कारः ततः प्रीतिः प्रीत्या जलं ततः स्फोटः ततः फेनः ततो गर्भः तस्मात् गर्भादेव सर्वमपि गर्भस्य छेदनेन च त्रिभुवनस्य रचना जाता। प्रथमं युगपञ्चकं भूमिमूलके बन्धके युगपञ्चकं स्तम्भ निबन्धने युगपञ्चकं दुर्गमेरुबन्धने युगपञ्चकं ब्रह्माण्डबन्धने युगाष्टकं गीतायाः गायत्र्याश्च आचरणे युगनवकं जलपूरणे युगद्वादशं दृढमाला जपकरणे युगविंशतिकं वनस्पतिवासने युगत्रयं त्रिभुवन त्रिशूलबन्धने युगञ्च ओङ्कारवादने गतम् एवं त्रिसप्ततिर्युगानि व्यतीतानि एवं कुर्वता स्वामिना। तदा तु अगोचरः अगम्य ब्रह्मा नरनारायणः देवो महेश्वरश्च एतेषां पूजनेन आवागमन प्रदक्षिणा अपसरति। तदा प्रथमरोपणता सत्यस्य सत्ये दत्तं दत्ते क्षमा क्षमायां गजः गजे नीलः नीले शेषः शेषः शिरसि धरिभ्रमिका तदुपरि रायः अनेन प्रयत्नेन सृष्टिः सृष्टा। शृणु ऋषिवर कर्णस्य कल्पस्य अवतारान् तत्र स्वयं स्वामी अवतरितः प्राप्नोतु पुण्यं
तद्रूपं विज्ञादयः अर्जये पुण्यम्। प्रथमं नाम नीलः अनिलः सूनुः शानः नानः ज्ञानं मेयानं सत्त्वं तेजः जलं कमलं पादः आद्यबिन्दुः नादबिन्दुः गजतत्त्वं प्रेमतत्त्वम् आद्यपुरुषः आद्यपुरुषादोङ्कारः आद्यादोङ्कारादचतुरो वेदाः तत्प्रकाराश्च आद्यः पुरुषान्नाभिचक्रम् ततः आद्य ब्रह्मा ततः सर्वसृष्टित्पत्तिः। चतुः कल्पावतार कथां शृणु ऋषिवर अधुना ब्रह्म विष्णुना आद्यावतार रूपं विज्ञाय पुण्यवित्तं प्राप्नोतु। प्रथमं नाम ओङ्कारः आदिनादः अविगत्यः अहेदः हवः कवः तत्त्वं धर्मः तेजः केवलिकः नादः होत्रा हरितव्य पुरुरवा अतितवंशी प्रेम ऋषिः प्रेमर्षिः अंशः स्वयं श्रीमत्स्य भगवान् श्रीमत्स्य भगवतः मना इतः उग्रसेनः अजुवन्तः बृहस्पतिः अशोमित्रः प्रिक्म ऋषिः अंशस्तु श्रीकुर्म भगवान् श्रीकुर्म भगवतः वसरतः दका इत कात्यायनः परजा इतः दाढम ऋषिः अंशस्तु श्रीवराह भगवान् श्रीवराह भगवतः देहेरः रूपकः केशवः नसखलिपत्यः गौतमः अम्बरीशः अंशस्तु श्री नृसिंह भगवान् श्री नृसिंह भगवतः मुनायकः वंशः वढनः वीरलोचनः काश्यप ऋषिः अंशस्तु श्रीवामन भगवान् श्रीवामन भगवतः मान्धाता पृथ्वीजयः असरतः जमदग्निः ऋषिः अंशस्तु श्री परशुराम भगवान् श्री परशुराम भगवतः रघुः नगुः ययातिः केवलिकः अजेपालः दशरथः अंशस्तु श्रीराम भगवान् श्रीराम भगवतः लवः पद्मः परीक्षितः वीरपालः वसुदेवः अंशस्तु श्रीकृष्ण भगवान् श्रीकृष्ण भगवतः प्रद्युम्नः सिस्थानः बिलस्थानः वेणीवत्सराजः सिंहराजः अंशस्तु श्रीबुद्ध भगवान् श्रीबुद्ध भगवतः योऽहं यंशः अद्य कलियुगे गुप्ततया प्रचलितः तस्मिन् हर्यंशे कलियुगान्ते धर्म संस्थापनाय अद्य विष्णु भगवतः य अन्तिम दशमोऽवतारः प्रकटितो भविष्यति तस्मै आद्याय विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय गद्गङ्गायै नमः। अथर्ववेदी गायत्री मंत्रः आदेशः हरिः ओम् ओम ओम ओंकारं कल्यङ्गकर्ता विशति विश्वपापं विश्वाधर्मः अरुद्धं पातकं धर्मो रेखामात्रः धर्म इति परिब्रह्मः अथर्ववेदः श्वेतवर्णः वर्णादि विष्णुः स विष्णुः नारायणः ब्रह्माङ्गं ब्रह्मांशादिपात्रः वर्णादि धर्मो म्लेच्छो भुज्जगति इच्छाङ्गो विष्णुर्नारायणः अतः परिवक्ष्यामि महाज्ञान भेदम् जम्बुद्वीपे कलांग पवित्रं वर्तमानं महाकलियुगे उपजायते नारायणः तेजो भविता अंगकर्ता प्रज्वालयति पातकम् अनादिपुरुषं मम जीवनं भवति आर्यागं परब्रह्म षोडशांगं मल्यंगं च सत्त्वानि सद्यात्रादि परमेश्वरः परब्रह्मः अनादिपुरुषः वेलांगं भवति कर्मायति परब्रह्म स्थले सेवांगं नमः सर्वमिति परब्रह्मः। ओम शांतिः शांतिः शांतिः। युगगुरुः महाराजः ओम श्री निष्कलंकिने नारायणाय नमो नमः। ओम श्री निष्कलंकी नारायण गायत्री मंत्रः। ओम नमः श्री निष्कलंकिने नारायणाय जनार्दनाय भस्मायुधाय विद्महे दिव्यनेत्राय धीमहि तन्नोज्वरहरः प्रचोदयात्। ओम शांतिः शांतिः शांतिः। मंत्रः विंशः कलशस्य विराजमान देवानां प्रदक्षिणा मंत्रः। आदेशः हरिः ओम् ओम परमकृपालोः परमात्मन आज्ञया प्रारभे। ओम नमो श्री युग गुरवे महाराजाय आद्य ब्रह्मणे विष्णवे
निरञ्जनाय निष्कलङ्किने नारायणाय तदाशिषा। श्री ब्रह्मवाचा, श्री विष्णुवाचा, श्री महेश्वरवाचा, श्री आद्यनारायणवाचा, श्री आद्यशक्तिवाचा, श्री मत्स्यवाचा, श्री कूर्मवाचा, श्री वराहवाचा, श्री नृसिंहवाचा, श्री वामनवाचा, श्री परशुरामवाचा, श्री रामवाचा, श्री कृष्णवाचा, श्री बुद्धवाचा, श्री निष्कलङ्की नारायणवाचा। यदि पूज्यते प्रदक्षिणाया घटपट्टे तर्हि सुगमो भवति स्वर्गमार्गः। युगगुरुः महाराजः। ॐ श्री निष्कलङ्किने नारायणाय नमो नमः। मन्त्रः एकविंशः। कलशाय उदीची अर्घदान मन्त्रः। आदेशः हरिः ओम्। ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे। ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय तदाशिषा। उदीची, दक्षिणा, प्राची, प्रतीची, चतुष्प्रकारकः जीवसर्गः, चतुष्प्रकारिका वाणी, चतुरो वेदाः, पञ्चदेवाः, सप्त ऋषयः, चतुर्दश भुवनानि, 10 अवताराः, ब्रह्मणः विष्णोः महेश्वरस्य च नित्यकुलपरिवारः। स्वामिन् त्वं कलशे कलां कुरु, घटे त्वद्वासं कारय। युगगुरुः महाराजः। ॐ श्री निष्कलङ्किने नारायणाय नमो नमः। मन्त्रः द्वाविंशः। कलशाय प्राचीत अर्घदान मन्त्रः। आदेशः हरिः ओम्। ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे। ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय तदाशिषा। धरा च नभश्च वायुश्च जलं च 18 भारीया औषधीः। 21 ब्रह्माण्डाः 7 द्वीपाः 7 समुद्राः 99,900 नद्यः 8 कुलपर्वताः 9 कुलसर्पाः 12 कुलमेघाः 10 दिशः 10मोऽवतारः श्रीनिष्कलङ्की नारायणः। हे स्वामिन् कलशे कलां कुरु, घटे त्वद्वासं कारय। युगगुरुः महाराजः। ॐ श्रीनिष्कलङ्किने नारायणाय नमो नमः। मन्त्रः त्रयोविंशः। कलशाय दक्षिणत अर्घदान मन्त्रः। आदेशः हरिः ओम्। ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे। ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय तदाशिषा। श्री तुलजा देवी सीता कुन्ती तारा द्रौपदी कनकाशक्तिः रुक्मिणी शक्तिर्माता कालिका योगमाया अलक्ष्येण निरञ्जनेन संसारो विस्तारितः। 88,000 ऋषयः 16 कोटि कुलपरिवारः 63 कोटि कुलपरिवारः
षट्पञ्चाशत्कोटिकुलपरिवारः नवनवतिकोटिसाङ्ख्याकुलपरिवारः षट्पञ्चाशत्कोटि मेघाकुलपरिवारः द्वात्रिंशत्कोटि किन्नरकुलपरिवारः त्रयस्त्रिंशत्कोटि देवताः अनन्तकोटित्रातः। हे स्वामिन् त्वं कलशे कलां कुरु घटे त्वद्वासं कारय। युगगुरुः महाराजः ॐ श्रीनिष्कलङ्किने नारायणाय नमो नमः। मन्त्रः चतुर्विंशः। कलशाय प्रतीचीत अर्घदान मन्त्रः। आदेशः हरिः ओम्। ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे। ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय। तदाशिषा सूर्याचन्द्रमसौ नवलक्षं तारकाः सप्त ऋषयः निरञ्जनः निराकारः सप्तनभःसु वैकुण्ठद्वारम्। युगगुरुवचनं यथा हि सत्पथ उत्तमः मुक्तिमार्गभेदः ब्रह्मद्वारम्। स्वामिन् कलशे कलां कुरु घटे त्वद्वासं कारय। युगगुरुः महाराजः ॐ श्रीनिष्कलङ्किने नारायणाय नमो नमः। मन्त्रः पञ्चविंशः। दशसु दिक्षु देवेभ्यः उदकेन अर्घदानमन्त्रः। आदेशः हरिः ओम्। ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे। ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय। तदाशिषा ओंकारः वृत्ताकारः ब्रह्म विष्णु शिवस्वरूप महाकारः पृथ्वीपतिः भूम्याकारः निरञ्जनः निराकारः। आद्येन स्थापितं स्तम्भचतुष्टयम् अधः पट्टः समारब्धः उपरि च कुम्भः कुम्भे स्थापितं चतुर्मूर्तिश्चतुष्टकम् अभ्यन्तरे च निरञ्जनः निराकारः। चतुरो पुरुषाः शक्तिः साररूपा अभ्यन्तरे सप्तदर्शनस्य आचारः। प्रदक्षिणायाः महादानं पूजायामो मेरुवत् आदेशं कृत्वा प्रोक्षिता आपः। तदानीं धरा च नभश्च स्थितं सत्यत्वेनैव चतस्रो दिशः कोणचतुष्टयं च खगोलं भूगोलं विस्तृतं सत्यसन्तोषेण हिरण्यगर्भः हिरण्यगर्भेण च विरचितः संसारः। कुम्भे सत्त्वगुणः कलशभेदः यज्ञः स्थापितः वारिमेधः यज्ञचिह्नं हि अथर्ववेदी तत्त्वं विश्वोत्पन्नं भोजनम् एकया मूर्त्या देवत्रयेण सृष्टि स्थापिता। तदा अद्य सत्पथ धर्म स्थापितः पापाश्च नाशयिताः। आशं पूरय वासं कुरु सत्त्वगुणं प्रकाशय कलशे कलां कुरु ऋषिवर जीवनं पावनी कुरु। विष्णु निरञ्जन निष्कलङ्की रूप त्वं सकल सृष्टिभूपः आद्य ब्रह्मणा प्रसादो विहितः स्थापितः सत्पथः तथा च नष्टानि पापांसि। आद्य ब्रह्मा हि निरञ्जनस्य देहः स्वामिन् तमसः उद्भूतः तमसी च समाहितः। युगगुरुः महाराजः ॐ श्रीनिष्कलङ्किने नारायणाय नमो नमः। ओम परमकृपालोः परमात्मन आज्ञया प्रारभे। ओम नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय।
तदाशिषा। आद्य नारायणाय नमः, आद्य शक्तये नमः, ब्रह्म विष्णु महेश्वरेभ्यो नमः, श्री निष्कलंकिने नारायणाय नमः, प्रथम पुरुषाय नमः, सप्तर्षिभ्यो नमः, हर्यंश नित्य कुल परिवाराय नमः, धरा नभोभ्यां नमः, जलवायुभ्यां नमः, सूर्याचंद्रमसोभ्यां नमः, रविमंडलाय नमः, ध्रुवमंडलाय नमः, नवलक्षतारकेभ्यो नमः, द्वादश मेघेभ्यो नमः, नवकुलनागेभ्यो नमः, सप्तसागरेभ्यो नमः, नवनवत्युत्तर नवशत नदीभ्यो नमः, गणपतये देवाय नमः, हनुमतये यतये नमः, अष्टवसुभ्यो नमः, एकादश रुद्रेभ्यो नमः, द्वादशादित्येभ्यो नमः, अश्वेभ्यां नमः, एकोनपञ्चाशन् मरुत्मण्डलेभ्यो नमः, एकविंशति ब्रह्माण्डेभ्यो नमः, चतुर्दश भुवनेभ्यो नमः, स्वर्मृत्युपातालेभ्यो नमः, सप्तवासरेभ्यो नमः, सप्तविंशति नक्षत्रेभ्यो नमः, पंचदश तिथिभ्यो नमः, द्वादश करणेभ्यो नमः, नवभ्यो ग्रहेभ्यो नमः, सप्तद्वीपेभ्यो नमः, नवखण्डेभ्यः पृथिव्यै च नमः, चतुर्विंशति देवेभ्यो नमः, अष्टकुल पर्वतेभ्यो नमः, अष्टादश भार औषधिभ्यो नमः, चतुर्वेदेभ्यो नमः, चतुष्प्रकाराय सर्गाय चतुष्प्रकारिकायै वण्यै च नमः, अग्नितेज पावकेभ्यो नमः, आद्यान्त मध्येभ्यो देवेभ्यो नमः, द्वादश राशिभ्यो नमः, कुलगोत्र देवताभ्यो नमः, पितृभ्यो नमः, उदिच्यर्वाचि प्राचि प्रतीचिभ्यो नमः, दश दिक्पालेभ्यो नमः, दश दिग्भ्यो नमः, नवनाथेभ्यो चतुरशीति सिद्धेभ्यो नमः, चतुष्षष्टि लक्ष देवीभ्यो नमः, अष्टाशीति सहस्र ऋषिभ्यो नमः, अशीति सहस्रोत्तर एक लक्ष सद्भ्यो महात्म्यभ्यो नमः, अष्टषष्टि तीर्थेभ्यो नमः, नवनवत्युत्तर कोटि जांघाभ्यो नमः, षट्पञ्चाशत् कोटि मेघाभ्यो नमः, द्वात्रिंशत् कोटि किन्नरेभ्यो नमः, पंचकोटि प्रह्लादाय नमः, सप्तकोटि हरिश्चंद्राय नमः, नवकोटि युधिष्ठिराय नमः, द्वादश कोटि युग गुरुदेवाय नमः, अनंत कोटि कमलाकुंभराय नमः, त्रयस्त्रिंशत् कोटि देवताभ्यो नमः, सर्वर्षि वरगत गंगायै नमः, दशावतारेभ्यो नमः, मुख्य सेवकाय नमः, चतुर्दश भुवन देवर्षिभ्यो नमः, करणकल्पस्य अनंत कोटि देवेभ्यो नमः, स्वामिन् अस्मदपराधान् क्षमस्व, सत्पथि स्थापय, लक्षाणां चतुरशीतिं वारय, त्रयस्त्रिंशत् कोटि मेलनंकारय, जम्बुद्वीपाधिपते युग गुरुः महाराजः। ओम श्री निष्कलंकिने नारायणाय नमो नमः। मंत्रः एकत्रिंशः, तत्र मंत्रः पञ्चमः, सर्वदेव ऋषिवर नैवेद्य मंत्रः, सर्वमान्यताः तथा दक्षिणायाः दानस्य मंत्रः, नैवेद्यस्य उपरि चरणामृतं तुलसी पत्रं च स्थापयित्वा मंत्रमुच्चार्य नैवेद्य संकल्पः कर्तव्यः। आदेशः हरिः ओम्। ओम परमकृपालोः परमात्मन आज्ञया प्रारभे। ओम नमो श्री युग गुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरंजनाय निष्कलंकिने नारायणाय तदाशिषा। हे स्वामिन् हरियंश पात्र त्वं जीवाधारः सृष्टि सृजनहारः जम्बुद्वीपे धृतोऽवतारः त्वम् अविचलः त्वद्वाचा अविचला त्वदासनम् अविचलम् त्वं स्थानस्वामी त्वं चतुर्दश भुवन रचनाकारः तव पारं तव निमित्तं तव ब्रह्म भोजन स्थाने तव मंदिरे तव देवस्थाने यः कोऽपि मुनिवरः ऋषिवरः सेवकः नीचः अधमाधमः नरः नारी च यस्य कस्यापि मनस ईहया तव भण्डारे भावं कृत्वा तव ब्रह्म भोजन स्थाने येन केनापि सेवकेन इष्टं स्यात् येन केनापि सेवकेन मुद्रा एकरूपकस्य शतभागः सूत्रं वस्त्रं कर्णं कङ्कणम् अणुः खादनं
ताम्रं रजतं हेमं कनकं ढबुम् अन्नं जलं पानं पुष्पं शाकं पाकः दाम महोर कोटि बदाद रजतं यः कोऽपि सेवकः तव सभायामागत्य गद्गद्गायां भवन्तं पूजयेत् आशिषं स्वीकुर्यात् तस्य 12 राशीनां स्वीकारं कुरु। हे स्वामिन्, सेवकानां हि अन्न जल भण्डार अखण्डी कुरु। आजीविकायाः लाभं देहि, आवागमनं शुभं कुरु, दुःखं दूरीकुरु। ऋषिवर सेवकेषु दयां कुरु। सेवकानां कृषौ लाभे व्यापारे लाभं कुरु, आवागमनं दूरीकुरु। एकं दानं सपादलक्ष परिमितं पुण्यम्, एकवारं दानं ऋषिवर देहि स सपादलक्ष परिमितं गृह्णीयात्। स्वामी श्री युगगुरु ब्रह्मा तस्य शाखां भरेत्। स्वामी श्री निरञ्जनः निष्कलङ्की नारायणः स्वसत्तां स्थापयेत्। हर्यंशकूलम् आद्य विष्णो निरञ्जन निष्कलङ्किन् नारायण त्वं सेवकानां रक्षां कुरु। सेवकानां पूजा पात्रस्य स्वीकारं कुरु। सेवकानां नियमेन धर्मेण च सत्पथ धर्मे भरितान् अस्मान् कुरु। दशांश सुकृतस्य मेलनं कारय, गद्गङ्गायां सहैव स्थापय। पंचम भागस्य स्वीकारं कुरु। हे विश्वम्भर, त्वं मेरु समानस्य दान दशांशस्य 32 नैवेद्य स्वीकारं कुरु। पृथिव्या प्रदक्षिणा फलं देहि, ऋषिवराणां पापं छेदय। अन्तिम वेलायाम् उद्धर, अन्तिम वेलायां दर्शनं देहि। धर्मं श्रद्धां च अखण्डी कुरु। 5 7 9 12 63 कोटीनां मेलनं कारय। लक्षाणां चतुरशीतिं निवारय। भक्तस्य कमलाकुंवरस्य संगे स्थापय। दशभिरङ्गुलिभिः दानं सहस्रगुणं पुण्यं, दशगुणं विश्वमस्मिन् मिलेत्, सहस्रगुणं चरमं प्राप्येत्। युगगुरुः महाराजः ॐ श्री निष्कलङ्किने नारायणाय नमो नमः। मंत्रः 32। नैवेद्यस्य अक्षतपात्रस्य मंत्रः। आदेशः हरिः ओम्। ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे। ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय। तदाशिषा हरिः विष्णुः चतुर्वेदी ब्रह्मा मोक्षदाता देवो महेश्वरः। सोऽपि देवाः तपस्तप्ताः कलशकीर्तनेन चतुर्युगेषु जीवा उद्धृताः। 5 7 9 12 63 कोटीनां मेलनं कारय। त्वं हर्यंशपात्र स्वामिन् भावं भक्तिं च साधय। नैवेद्यं प्रसादं चिन्नम् आतिथ्यं दशांशं सुकृतं मूल्यम् 1 रूप्यकस्य 100 भागं। पत्रं पुष्पं फलम् अन्नं शाकं पाकं च भक्तेरुपसनायाश्च स्वीकारं कुरु। स्वामिन् त्वयि समर्पितः त्वदाशयादेव अक्षयं पात्रम् अखण्डीकुरु। स्वामिन् गतगङ्गायां प्रकाशीकुरु। हे अन्नपूर्णे मातः जलं पूरय। गणेश ऋद्धिं सिद्धिं च दद्यात्। भवानी माता भवानी गता ब्रह्म पार्श्वं महादेव स्वामिन् भोजनं परिवेशय। ऋद्धिं सिद्धिं च देहि दासाय। दासस्य भण्डारं भर सुखिनः स्याम। अन्नदेव पूर्ण जालन्धर मुख्यः। युगगुरुः महाराजः ॐ श्री निष्कलङ्किने नारायणाय नमो नमः। मंत्रः 55तमः। कलशात् अक्षत ब्रह्मोत्थापन मंत्रः। आदेशः हरिः ओम्। ॐ परमकृपालोः परमात्मन आज्ञया प्रारभे। ॐ नमो श्री युगगुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरञ्जनाय निष्कलङ्किने नारायणाय। तदाशिषा अक्षत ब्रह्मणि जीवं धारयेत् तर्हि जीवस्य भवेद् उद्धारः। सृष्टेः स्रष्टा
यमो रुष्टः किं कुर्यात् यस्य रक्षकः कर्ता कर्तारं मन्यस्व कलशं नम कलशं बहुमन्यस्व 33 कोटि देवा आगताः ते स्वामिनं ध्यायन्ति सेवन्ते ते सफलाः भवन्ति स्वामिन् गुरुस्वीकारं नरनारायणः संगतः साक्षात् युगगुरुस्वामी सत्त्वगुणसारः यो जीवः सत्त्वगुणेन संगतः तस्य गमनागमनस्य परिभ्रमणानि निवृत्तानि कायो भूमिः जीवो मरः अमरपुरे वासः युगगुरोराशिषा नारायणस्य दर्शनं स्यात् युगगुरोराशिर्लभ्येत चेत् अमरगोष्ठिकः अमरपुरीं व्रजेत् अत्र कर्म अर्जयम् आमश्चेत् दर्शनं स्वामिनो भवति ओम नमः श्री निष्कलंकी नारायणाय जनार्दनः अलक्ष्य निरंजनः पीतांबरः केशवः माधवः दामोदरः मधुसूदनः गरुडध्वजः आद्यो विष्णुर्नारायणो देवः ओंकारं सेवस्व 37 युगानि 84 चक्रं तव मध्ये आद्य बुद्ध श्रेष्ठ नामा अजापि आद्यंत स्वामी त्वमसि युग गुरुः महाराजः ओम श्री निष्कलंकिने नारायणाय नमो नमः। मंत्रः षट्पञ्चाशत्तमः गतिगंगायाः प्रोक्षण मंत्रः आदेशः हरिः ओम ओम परमकृपालोः परमात्मन आज्ञया प्रारभे ओम नमो श्री युग गुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरंजनाय निष्कलंकिने नारायणाय तदाशिषा स्वामिन् त्वम् आद्यो निरंजनो निराकारः निष्कलंकी नारायण रूपः तिसॄणां मूर्तीनाम् एकं रूपम् आद्य पुरुषादोंकारः त्वं सृष्टेः स्रष्टा भित्त्वा अंडं सृष्टः संसारः तिसॄणां मूर्तीनाम् एको विचारः सप्त समुद्राः एकाकाराः खगोले भूगोले सचराचरं स्वर्गः मृत्युः पातालं जलं स्थलं पर्वताः समुद्राश्च सप्त भूः स्थावरं जंगमं ग्रामः सीमा वैभवं नगराणि नवखण्डे 84 मूलके 1विंशति ब्रह्माण्डानि माया वसुन्धरा च त्वया सृष्टा आसनं सिंहासनं घटपीठे त्रयो देवाः मिलित्वा एका मूर्तिः कलशे कलाधृता स्वामिन् त्वं सत्त्वगुण दिव्यामृत प्रोक्षणं कुरुष्व तव जीवान् तव शरणे रक्षस्व युग गुरुः महाराजः ओम श्री निष्कलंकिने नारायणाय नमो नमः। मंत्रः सप्तपञ्चाशत्तमः गद्गंगायाः दिव्यचरणामृतपान मंत्रः अथर्ववेदो नित्यं प्राप्तः अजपा जपेनामरः कायः आद्यन्तयोर्देहि दर्शनं धर्मं सुरक्षितं कुरु विश्वासमखण्डं रक्ष सत्यं तितिक्षां देहि कोटि कोटिषोपराधान् छिन्धि यो मार्गयते समुच्चेत यो बिभेति सतरति निष्कलंकी नारायणस्य सत्व गुण दिव्यामृत चुलुकं यः ऋषिवरः पिबति स जीवः अनंत कोटि संघे लभ्येत युग गुरुः महाराजः ओम श्री निष्कलंकिने नारायणाय नमो नमः। मंत्रः अष्टपञ्चाशत्तमः मुख्य महाराजस्य दिव्यामृतपान मंत्रः आदेशः हरिः ओम ओम परमकृपालोः परमात्मन आज्ञया प्रारभे ओम नमो श्री युग गुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरंजनाय निष्कलंकिने नारायणाय तदाशिषा त्वं देवो निरंजनो निराकारः निष्कलंकी नारायणो दशमोऽवतारः हे ईश्वर युगे युगे ब्रह्मा त्वं सत्व गुण दिव्यामृत चूलुकं प्रोक्षणेन सत्य पातालाम् 21 ब्रह्माण्डानां बन्धान बन्धिताः त्वं दिव्य गुण दिव्यामृत चुलुक प्रोक्षणेन अबध्निताः बन्धान् ब्रह्मा विष्णुर्महेश्वरस्य कलशे कलां धृत्वोपविष्टाः ते सत्वगुण दिव्य चरणामृत चुलुक प्रोक्षणेन बद्धाः स्वामिन् त्वं हरियांशस्य हंसो राजा परिदेवस्य समूहः ओंकारे वसते स्वामी पाताले देवता भूमिराकाशं पवनो जलं गुप्तानि प्रकटितानि कुले गोत्रे अन्यवेलासु यः कश्चित् सत्वगुण दिव्यामृत चुलुकं कांक्षते तस्य जीवस्याशां पूरय
आद्यो ब्रह्मा घटपीठम स्थापयत् चतुर्दिक्षु प्रसारिता आशिषः अनन्तरूपेण कृतानि चरित्राणि कर्ता मूर्तिमान् स एव युगगुरुः महाराजः। ॐ श्री निष्कलंकिने नारायणाय नमो नमः। मंत्रः एकोनषष्ठीतमः कलशोत्थापन मंत्रः। आदेशः हरिः ओम्। ओम परमकृपालोः परमात्मन आज्ञया प्रारभे। ओम नमो श्री युग गुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरंजनाय निष्कलंकिने नारायणाय तदाशिषा। ओंकारः ओम नमः श्री निष्कलंकिने नारायणाय। मनस्नेहेन बद्धानि जलानि कुंभे तिष्ठन्ति जलैर्बद्धा कुंभाः सन्ति जलेन विना कुंभो न भवति ज्ञानेन बद्धं मनो भवेत् गुरुं विना ज्ञानं न जायते। आद्य कुंभ कलश घटी उत्पन्न जलेन भरणं ते आद्य कुंभाः सदा उत्पन्नाः उत्तमाः तेषां कुंभानां क्रमेण पूजनमस्तु। स्वामिन् आद्य युग गुरु ब्रह्मणः आशिषा दर्शनं लभेत। हे स्वामिन् तेषां जीवानां कारणात् अभवत् युग गुरुराद्यो ब्रह्मा। ओंकार आद्य उन्नादः हरिः सः महाबलवान् देवः। अद्य कलियुगे हरिरलक्ष्य निरञ्जनम् अवतार पात्रम्। हे स्वामिन् ते नरा उत्तमाः उत्पन्नाः ये मन्यन्ते ये पूज्यन्ते ये लभन्ते कृपा महालयम् अमर भोजनम् अमरपुरवासम् ये न मन्यन्ते ये न पूजयन्ते ते जीवाः प्रयान्ति घोरम् अन्धकारम्। हे स्वामिन् ते जीवा भवे भवे निमज्जन्ति सैषास्ति युग गुरोर्वाचा। प्रथमे युगे चत्वारि स्वरूपिणी श्री मत्स्यः श्री कूर्मः श्री वराहः श्री नृसिंहः। द्वितीये त्रेधा युगे त्रीणि स्वरूपाणि श्री वामनः श्री परशुरामः श्री रामः। तृतीये द्वापर युगे द्वे स्वरूपे श्री कृष्णः श्री बुद्धः। अस्मिन् कलियुगे एकं स्वरूपं श्री निष्कलंकी नारायणः। घटपीठं स्थापयित्वा ऋषयः उद्धारिताः दैत्याः निहिता पाताले। एतेन सत्वगुण दिव्यामृत चरणामृतेन सिद्धो राजा प्रह्लादः। पंचकोटि जीवानां सिद्धानि कार्याणि एतेन सत्वगुण दिव्यामृत चरणामृतेन सिद्धो राजा हरिश्चंद्रः। गुरोर्वचनेन त्यक्तं राज्यम् एतेन सत्वगुण दिव्यामृत चरणामृतेन सिद्धो राजा युधिष्ठिरः। पंच पांडवाः त्यक्त्वा अन्तो राज्यम्। नवकोटि जीवानां सिद्धानि कार्याणि एतेन सत्वगुण दिव्यामृत चरणामृतेन सिद्धो युग गुरुः। युग गुरोराशिषा शास्त्र रुद्धि रचिता। द्वादश कोटि जीवानां सिद्धानि कार्याणि नियमे जलम नियमे स्थलम नियमे बद्धः सेतुः। युग गुरुर्ब्रह्मोपविष्टो जम्बुद्वीपे कुमारिका क्षेत्रे घटपीठं प्रक्षालितं घटपीठं स्थापितं ऋषय उद्धारितः दैत्या निहता पाताले। स्वामिन् सत्याय ते नमः। एष एव सत्वगुण दिव्यामृत चरणामृतस्य विचारः। युग गुरुर्ब्रह्मा कथ्यते श्री स्वामिने वाचा। गगनमण्डले अमृतरसो भवति तत्र निरञ्जनवासः स गुरवो भवन्ति ते भूरि भूरि पिबन्ति न गुरवो यान्ति पिपासिताः। युग गुरुः महाराजः। ओम श्री निष्कलंकिने नारायणाय नमो नमः। मंत्रः षष्ठीतमः पीठ उत्थापन मंत्रः। आदेशः हरिः ओम्। ओम परमकृपालोः परमात्मन आज्ञया प्रारभे। ओम नमो श्री युग गुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरंजनाय निष्कलंकिने नारायणाय तदाशिषा। हे स्वामिन् सत्यस्त्वं पवित्रस्त्वं आद्यस्त्वं अन्त्यस्त्वं प्रकटस्त्वं गुप्तस्त्वं दातात्वं ईश्वरस्त्वं नित्यस्त्वं कर्तात्वं दयानिधिस्त्वं दयामयस्त्वं त्वं यत् कुरुषे तद्भवति। तव मन्दिरद्वारं यः आगच्छति स सकल संघाय रोचते। अस्माकम् अपराधान् क्षमस्व अन्यापराधान् मा कारय। 5 7 9 12 त्रयस्त्रिंशत् कोटि महाप्रलयान् प्रदेहि।
चतुरशीति लक्ष जन्म भ्रमणानि निवर्तय सकल संघाय दर्शनं देहि सेवकः क्षुधार्थी उदारार्थी अस्ति अस्माकं सर्वापराधान् क्षमस्व। युग गुरुः महाराजः। ओम श्री निष्कलंकिने नारायणाय नमो नमः। मंत्रः एकषष्ठीतमः प्रसाद ग्रहण मंत्रः। आदेशः हरिः ओम। ओम परम कृपालोः परमात्मन आज्ञया प्रारभे। ओम नमो श्री युग गुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरंजनाय निष्कलंकिने नारायणाय तदाशिषा। स्वामिन् भवान् सृष्टिकर्ता न एवं अद्य अयम् अतिथि व्यवहाराय भवतः प्रियः भवते एव भवद्भोजन स्थले गृह्णातु अन्न जलाहारं पत्र पुष्प भोजनं सकल संघं दयादृशां पश्यतु भवत्तेजः प्रकटीकरोतु सेवकं दयादृशा पश्यतु अनंत जीवाः तपसा आयाताः एवं देवो वेदात्मना इक्षते युग गुरुणा ब्रह्मणा तर्पिताः चतुर्वेदो ब्रह्मा साक्षात् स्वामिना अधिकारात् अन्नम् अन्नं सेवया आप्तं यद्दत्रं तत्र एव उपलब्धं सत्यानीतं प्रेम पक्वं संन्यस्तान्नं ब्रह्मार्पणेन भुक्तं स्वामिन् भवते प्रेषितं। युग गुरुः महाराजः। ओम श्री निष्कलंकिने नारायणाय नमो नमः। मंत्रः द्विषष्ठीतमः प्रसाद ग्रहण अनन्तरम् आशीर्मन्त्रः। आदेशः हरिः ओम। ओम परम कृपालोः परमात्मन आज्ञया प्रारभे। ओम नमो श्री युग गुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरंजनाय निष्कलंकिने नारायणाय तदाशिषा। एकं विपुलदानं सहस्र परिमितं पुण्यं देह विश्वं सहस्र जीवाश्च नितरां सेवकं रक्षतु विश्वासम् अखण्डीकरोतु धर्म मार्गे स्थापयतु स्वामिन् साहाय्यं ददातु यन्निधितो हि प्रसादगमनं तं निधिं रक्षतु स्वामिन् भवत्प्रसादः भवता दत्तः सेवकेन गृहीतः प्रकाशो जातः स्वामिने भवते प्रेषितः। युग गुरुः महाराजः। ओम श्री निष्कलंकिने नारायणाय नमो नमः। मंत्रः त्रिषष्ठीतमः वारी यज्ञ महापूजा समाप्तौ गतगंगा विसर्जन मंत्रः। आदेशः हरिः ओम। ओम परम कृपालोः परमात्मन आज्ञया प्रारभे। ओम नमो श्री युग गुरवे महाराजाय आद्य ब्रह्मणे विष्णवे निरंजनाय निष्कलंकिने नारायणाय तदाशिषा। स्वामिन् आवागमनम् अवरुणद्धु सर्वविघ्नम् अपासारयतु दुर्जनान् दूरीकरोतु वाटिकां समृद्धां करोतु सदाजिकां ददतु जगद्व्यवहारे लज्जां स्थापयतु भवत्कृपया धर्मेण च भवद्दशांश कृपया भवत्क्रियाम् आचरेम भवद्गतगंगाम् अनुकम्पन्तु हे जम्बुद्वीप स्वामिन् सहस्रद्वीपे भरतखण्डे कुमारिका क्षेत्रे गुर्जर देशे भवतस्थानं भवान् आयातु निवसतु प्रेरणा पीठधाम्नि भवान् अनंत कोटि जीव कार्यं करोतु हे आद्य विष्णु निरंजन नारायण स्वामिन् भवान् सेवकानाम् आपदां दूरीकरोतु चतुरशीति लक्ष प्रदक्षिणां दूरीकरोतु त्रयस्त्रिंशत् कोटि मेलनं कारयतु। युग गुरुः महाराजः। ओम श्री निष्कलंकिने नारायणाय नमो नमः।